कनकधारास्तोत्रम् कनकलक्ष्मीस्तवः श्रीशङ्कराचार्यकृतम् अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गने वुकुलाभरणं तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधती वदने मुरारेः प्रं प्रेमत्रपा प्रणीतानि गतागतानि मालादृशोर्मधुकरीव महोत्पले यासा मे श्रियं दिशतु सागरसंभवायाः विश्वामरेन्द्रपदविभ्रमदान दक्षमानन्दहेतुरधिकं मधु विद्विषोऽपि ईषन्निषीदतु मयि क्षणमीक्षणार्धमिन्द वरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दमानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मुरुजितश्रितकौस्तु भेया विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिलितो रसिकैटभारेः धराधाराधरे स्मृति या तडिदङ्गनेव मातुः समस्तजगतां महनीय मूर्ति भद्राणि मे दिशतु प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं जमकराकरकन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विषण्ये दुष्कर्मघर्ममपनीयचिराय दूरं नारायणप्रणयिने ना नयनाम्बुवाहः इष्टा नराय या द्राग् दृष्टा श्रीविष्टपपदम् सुलभं भजन्ते दृष्टिः प्ररुष्टकमलोदर पुष्टिं कृशिष्टमम पुष्करविष्ठरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिशु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदरिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु ब्रह्म भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शाङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसि स्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये <coughs> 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 यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमानसैस् तो अमुरार हृदयेश्वरीं भजे सरस जनलयै सरोजहस्ते दवलतरान सुकगंदमाल्यशोभे भगवती हरि वल्लभे मनोग्ने त्रिभुवन भूतिकरी प्रसीदमयहम दिघस्थि भेख करक कुम्भा मुखाव श्रुष्ट स्वरवाहिने प्रातर्नमामि जगतां जननीम शेषलोकादिनाथगृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमन्दयायाः स्तुवन्ति ये स्तुतिभिरमोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमाम् गुणाधिका गुरुतर भाग्य भाजिनो भवन्ति ते भुवि बुध भाविताशयाः बोले श्री कनक लक्ष्मी माता की जय श्री सद्गुरुनाथ महाराज की जय